नित्यसङ्काशायै नमः सहस्रनयनोज्ज्वलायै नमः संयनोपरिसंस्थानायै नमः धीरायै नमः जीमूतनिस्वनायै नमः मत्तमातङ्गगमनायै नमः हिरण्यकमलासनायै नमः धीजनोद्धारनिरतायै नमः योगिन्यै नमः योगधारिण्यै नमः नटनाट्यैकनिरतायै नमः प्रणवादक्षरात्मिकायै नमः घोराचारक्रियास्तकायै नमः दारिद्र्यच्छेदकारिण्यै नमः यादवेन्द्रकुलोद्भूतायै नमः तुरीयपदगामिन्यै नमः गायत्र्यै नमः गोमात्यै नमः गङ्गायै नमः गौतम्यै नमः गरुडासनायै नमः गेयायै नमः गानप्रियायै नमः गौर्यै नमः गोविन्दपरिपूजितायै नमः गन्धर्वनगराकारायै नमः गौरवर्णायै नमः गणेश्वर्यै नमः गुणाश्रयायै नमः गुणवत्यै नमः गुह्यकायै नमः गणपूजितायै नमः घनत्रयसमायुक्तायै नमः गुणत्रयविवर्जितायै नमः गुहावासायै नमः गुहाचारायै नमः गुह्यायै नमः गन्धर्वरूपिण्यै नमः गार्गप्रियायै नमः गुरुपदायै नमः गुह्यलिङ्गांकधारिण्यै नमः सावित्र्यै नमः सूर्यतनयायै नमः सुषुम्ननाडिभेदिन्यै नमः सुप्रकाशायै नमः सुखासीनायै नमः सुव्रतायै नमः सुरपूजितायै नमः सुषुप्त्यवस्थायै नमः सुदत्यै नमः सुन्दर्यै नमः सागराम्बरायै नमः सुधांशुबिम्बवदनायै नमः सुस्तन्यै नमः सुविलोचनायै नमः शुभ्रांशुनासायै नमः सृस्रोण्यै नमः संसारार्णवतारिण्यै नमः सामगानप्रियायै नमः साध्व्यै नमः सर्वाभरणभूषितायै नमः सीतायै नमः सर्वाश्रयायै नमः संध्यायै नमः सफलायै नमः सुखदायिन्यै नमः वैष्णव्यै नमः विमलाकारायै नमः महेन्द्र्यै नमः मातृरूपिण्यै नमः महालक्ष्म्यै नमः महासिद्ध्यै नमः महामायायै नमः महेश्वर्यै नमः मोहिन्यै नमः मदनाकारायै नमः मधुसूदनसोदर्यै नमः मीनाक्ष्यै नमः क्षेमसंयुक्तायै नमः नागेन्द्रतनयायै नमः रमायै नमः त्रिविक्रमपदाक्रान्तायै नमः त्रिस्वरायै नमः त्रिविलोचनायै नमः सूर्यमण्डलमध्यस्थायै नमः चन्द्रमण्डलसंस्थितायै नमः वाहिनीमण्डलमध्यस्थायै नमः वायुमण्डलसंस्थितायै नमः व्योममण्डलमध्यस्थायै नमः चक्रस्थायै नमः कालचक्रविधानज्ञायै नमः चन्द्रमण्डलदर्पणायै नमः ज्योत्स्नातपेनलिम्पाङ्ग्यै नमः महामारुतवीजितायै नमः सर्वमन्त्राश्रितायै नमः धेनवे नमः पापज्ञे नमः परमेश्वर्यै नमः चतुर्विंशवर्णरूढ्यायै नमः चतुर्वर्गफलप्रदायै नमः ममदेहराक्षसाग्न्यै नमः षट्कुक्ष्यै नमः त्रिपादायै नमः त्रिपदायै नमः शिवायै नमः जपपारायणप्रीतायै नमः ब्राह्मण्यफलदायिन्यै नमः महालक्ष्म्यै नमः महासम्पत्तिदायिन्यै नमः करुणामूर्त्यै नमः भक्तवत्सलायै नमः। ओम श्री गायत्री देवी अष्टोत्तर शतनामावली पूजां समर्पयामि।